श्रीमहालक्ष्मी स्तोत्रम्। श्रीगणेशाय नमः। श्रीपराशर उवाच। सिंहासनगतः शक्रः सम्प्राप्य त्रिदिवं पुनः देवराज्ये स्थितो देवीं तुष्टावाब्जकरां ततः। इन्द्र उवाच। नमस्ये सर्वलोकानां जननीमब्जसम्भवां श्रियमुन्निद्रपद्माक्षीं विष्णुवक्षस्थलस्थितां पद्मालयां पद्मकरां पद्मपत्रनिभेक्षणां वन्दे पद्ममुखीं देवीं पद्मनाभप्रियामहम्। त्वं सिद्धिस्त्वं स्वधा स्वाहा सुधा त्वं लोकपावनी सन्ध्या रात्रिः प्रभाभूतिर्मेधा श्रद्धा सरस्वती राजविद्या महाविद्या गुह्यविद्या च शोभने आत्मविद्या च देवी त्वं विमुक्तिफलदायिनी आन्वेक्षके त्रयी वार्ता दण्डनीतिस्त्वमेव च सौम्या सौम्यैर्जगद्रूपैस्त्वयैतद्देवि पूरितं का त्वन्या त्वामृते देवी सर्वयज्ञमयं वपुः अध्यास्ते देवदेवस्य योगचिन्त्यं गदाभृतः त्वया देवि परित्यक्तं सकलं भुवनत्रयं विनष्टप्रायमभवत् त्वयेदानीं समेधितं दाराः पुत्रास्तथा गारा सृहद्धान्यधनादिकं भवत्येतन्महाभागे नित्यं त्वद्वीक्षणान्नृणाम् शरीरारोग्यमैश्वर्यमरिपक्षक्षयः सुखं देवि त्वद्दृष्टिदृष्टानां पुरुषाणां न दुर्लभं त्वमम्बा सर्वभूतानां देवदेवो हरिः पिता त्वयैतद्विष्णुना चाम्ब जगद्व्याप्तं चराचरं मानः कोशस्तथा गोष्ठं मा गृहं मा परिच्छदं मा शरीरं कलत्रं च त्यजेथाः सर्वपावनी मा पुत्रान् मा सुहद्वर्गान् मा पशून् मा विभूषणं त्यजेथा मम देवस्य विष्णोर्वक्षः स्थलाश्रये सत्त्वेन सत्यशौचाभ्यां तथा शीलादिभिर्गुणैः त्यजन्ते ते नराः सद्यः सन्त्यक्ता ये त्वयामले त्वयावलोकिताः सद्यः शीलाद्यैरखिलैर्गुणैः कुलैश्वर्यैश्च पूज्यन्ते पुरुषा निर्गुणा अपि सश्लाघ्यः सगुणी धन्यः सकुलीनः सबुद्धिमान् शशूरः स च विक्रान्तो यस्त्वया देवि वीक्षितः सद्यो वैगुण्यमायान्ते शीलाद्याः सकला गुणाः पराङ्गमुखे जगद्धात्री यस्य त्वं विष्णुवल्लभे न ते वर्णयितुं शक्ता गुणान् जिह्वापि वेधसः प्रसीद देवि पद्माक्षी मास्त्याक्षीः कदाचन। श्रीपराशर उवाच। एवं श्रीः संस्तुता सम्यक् प्राह हृष्टा शतक्रतुं शृण्वतां सर्वदेवानां सर्वभूतस्थिता द्विज। श्रीरुवाच। परितुष्टास्मि देवेश स्तोत्रेणानेन ते हरे वरं वृणीष्व यत्तिष्ठो वरदाहं तवागता। इन्द्र उवाच। वरदा यदि मे देवी वरार्हो यदि वाप्यहं त्रैलोक्यं न त्वया त्याज्य मे समेस्तु वरः परः स्तोत्रेण यस्तथैतेन त्वां स्तोष्यत्यब्धिसम्भवे स त्वया न परित्याजो द्वितीयोऽस्तु वरो मम। श्रीरुवाच। त्रैलोक्यं त्रिदशश्रेष्ठा न सन्त्यक्ष्यामि वाशव दत्तो वरो मयायं ते स्तोत्राराधनतुष्टया यश्च सायं तथा प्रातः स्तोत्रेणानेन मानवः स्तोष्यते चेन्न तस्याहं भविष्यामि पराङ्मुखे। श्रीपराशर उवाच। एवं वरं ददौ देवी देवराजाय वै पुरा मैत्रेय श्रीमहाभागा स्तोत्राराधनतोषिता भृगोः ख्यात्यां समुत्पन्नाः श्रीः पूर्वमुदधेह पुनः देवदानवयत्नेन प्रसूतामृतमन्थने एवं यदा जगत्स्वामी देवराजो जनार्दनः
अवतारः करोत्येषा तदा श्रीस्तत्सहायनी। पुनश्च पद्मा सम्भूता यदादित्यो भवद्धरिः। यदा च भार्गवो रामस्तदा भूद्धरणे त्वेयं। राघवत्वे भवत्सीता रुक्मणी कृष्णजन्मनि। अन्येषु चावतारेषु विष्णोरेखानपायनी। देवत्वे देवदेहेयं मानुषत्वे च मानुषे। विष्णोर्देहानुरूपां वै करोत्येषात्मनस्तनुं। यश्चैतशृणुयाज्जन्म लक्ष्म्या यश्च पठेन्नरः। श्रियो नाव्यच्युतिस्तस्य गृहे यावत् कुलत्रयम्। पठ्यते येषु चैवर्षे गृहेषु श्रीस्तवं मुने। अलक्ष्मीः कलहाधारा न ते स्वास्ते कदाचन। एतत्ते कथितं ब्रह्मन् यन्मां त्वं परिपृच्छसि। क्षीराब्धौ श्रीर्यथा जाता पूर्वं भृगुसुता सती। इति सकलविभूत्यवाप्तिहेतुः। स्तुतिर्यमिन्द्रमुखोद्गता हि लक्ष्म्या। अनुदिनमिह पठ्यते नृभिर्यैर्वसति न तेषु कदाचिदप्यलक्ष्मीः। वसति न तेषु कदाचिदप्यलक्ष्मीः। श्री विष्णुपुराणे महालक्ष्मी स्तोत्रं सम्पूर्णम्। श्रीसूक्तम्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः। तां महावः जातवेदो लक्ष्मीमनपगामिनीं। यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम्। अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं। श्रियं देवीमुपहवे श्रीर्मा देवी जुषताम्। कांसोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं। पद्मे स्थितां पद्मवर्णां तामिहोपहवे श्रियम्। चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां। तां पद्मिनीमीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः। तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः। उपैतु मां देवसखः कीर्तिश्च मणिना सह। प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे। चोत्पिपाशामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम्। अभूतिमसमृद्धिं च सर्वां निर्नुद मे गृहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टाङ्करीषिणीम्। ईश्वरीं सर्वभूतानां तामिहोपहवे श्रियम्। मनसः काममाकुतिं वाचः सत्यमसीमहि। पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः। कर्दमेन प्रजा भूता मयि सम्भव कर्दम। श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु स्निग्धानि चिकले तव समे गृहे। निच देवीं मातरं श्रियं वासय मे कुले। आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं। चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः। आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं। सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः। तां महावः जातवेदो लक्ष्मीमनपगामिनीं। यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देयं पुरुषानहम्। यः शुचिः प्रयतो भूत्वा जुह्यादाज्यमन्वहम्। श्रियः पञ्चदशर्चञ्च श्रीकामः सततं जपेत्। श्रियः पञ्चदशर्चञ्च श्रीकामः सततं जपेत्। श्रीकनकधारास्तोत्रम्। वन्दे वन्दारुमन्दार मिन्दिरानन्दकन्दलम्। अमन्दानन्दसन्दोह बन्धुरं सिन्धुराननम्। अङ्गं हरेः पुलकभूषणमाश्रयन्ति।
भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधति वदने मुरारेः प्रेमत्रपाप्रणिहितानि गतागतानि मालादृशोर्मधुकरेव महोत्पलेया श्यामे श्रियं दिशतु सागरसम्भवायाः विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निषीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्ष्मनेत्रम् भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाः वाह्वन्तरे मधुजितः श्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमा वहतु मे कमलालयायाः कालाम्बुदालिललितो रसिकैटभारे धाराधरे स्फुरति या तडिदङ्गनेव मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापतेत्तदिह मन्थरमीक्षणार्धम् मन्दालसं चमकरालयकन्यकायाः दद्याद्दयानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशौ विसण्डे दुष्कर्मघर्ममपनीय चिराय दूरं नारायणप्रणयनीनयनाम्बुवाहः इष्टाविशिष्टमतयोऽपि यया दयार्द्र दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिः प्रहृष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करविष्टरायाः गीर्देवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षी त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये यत्कटाक्षसमुपासनाविधिः
सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैः त्वां मुरारिहृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलतमांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यम् दिग्घस्तिभिः कनककुम्भमुखावसृष्ट स्वर्वाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेष लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय मां किञ्चनानां प्रथमं पात्रमकृत्रिमं दयाया स्तुवन्ति ये स्तुतिभिरमीभिरन्वहम् त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाः भवन्ति ते भुवि बुधभाविताशयाः। श्रीमच्छङ्कराचार्यकृतं श्रीकनकधारास्तोत्रं सम्पूर्णम्। श्रीमहालक्ष्मीस्तोत्रं श्रीगणेशाय नमः। श्रीपराशर उवाच सिंहासनगतः शक्रः सम्प्राप्य त्रिदिवं पुनः देवराज्ये स्थितो देवीं तुष्टावाब्जकरां ततः इन्द्र उवाच नमस्ये सर्वलोकानां जननीमब्जसम्भवां श्रियमुन्निद्रपद्माक्षीं विष्णुवक्षस्थलस्थितां पद्मालयां पद्मकरां पद्मपत्रनिभेक्षणां वन्दे पद्ममुखीं देवीं पद्मनाभप्रियामहम् त्वं सिद्धिस्त्वं स्वधा स्वाहा सुधा त्वं लोकपावनी संध्या रात्रिः प्रभाभूतिर्मेधा श्रद्धा सरस्वती राजविद्या महाविद्या गुह्यविद्या च शोभने आत्मविद्या च देवी त्वं विमुक्तिफलदायिनी आन्वेक्षके त्रयी वार्ता दण्डनीतिस्त्वमेव च सौम्या सौम्यैर्जगद्रूपैस्त्वयैतद्देवि पूरितं का त्वन्या त्वामृते देवी सर्वयज्ञमयं वपुः अध्यास्ते देवदेवस्य योगचिन्त्यं गदाभृतः त्वया देवि परित्यक्तं सकलं भुवनत्रयं विनष्टप्रायमभवत् त्वयेदानीं समेधितं दाराः पुत्रास्तथा गारा सुहृद्धान्यधनादिकं भवत्येतन्महाभागे नित्यं त्वद्वीक्षणान्नृणां शरीरारोग्यमैश्वर्यमरिपक्षक्षयः सुखं देवि त्वद्दृष्टिदृष्टानां पुरुषाणां न दुर्लभं त्वमम्बा सर्वभूतानां देवदेवो हरिः पिता त्वयैतद्विष्णुना चाम्ब जगद्व्याप्तं चराचरं मानः कोशस्तथा गोष्ठं मा गृहं मा परिच्छदं मा शरीरं कलत्रं च त्यजेथाः सर्वपावनी मा पुत्रान् मा सुहद्वर्गान् मा पशून् मा विभूषणं त्यजेथा मम देवस्य विष्णोर्वक्षः स्थलाश्रये सत्त्वेन सत्यशौचाभ्यां तथा शीलादिभिर्गुणैः त्यजन्ते ते नराः सद्यः सन्त्यक्ता ये त्वयामले त्वयावलोकिताः सद्यः शीलाद्यैरखिलैर्गुणैः कुलैश्वर्यैश्च पूज्यन्ते पुरुषा निर्गुणा अपि सश्लाघ्यः सगुणी धन्यः सकुलीनः सबुद्धिमान् शशूरः स च विक्रान्तो यस्त्वया देवि वीक्षितः सद्यो वैगुण्यमायान्ते शीलाद्याः सकला गुणाः पराङ्गमुखे जगद्धात्रे यस्य त्वं विष्णुवल्लभे न ते वर्णयितुं शक्ता गुणान् जिह्वापि वेधसः
प्रसीद देवी पद्माक्षी मास्त्याक्षी कदाचन। श्रीपराशर उवाच एवं श्रीः संस्तुता सम्यक् प्राह हृष्टा शतक्रतुम् शृण्वतां सर्वदेवानां सर्वभूतस्थिता द्विज। श्रीरुवाच परितुष्टास्मि देवेश स्तोत्रेणानेन ते हरे वरं वृणीष्व यत्तिष्ठो वरदाहं तवागता। इन्द्र उवाच वरदा यदि मे देवी वरार्हो यदि वाप्यहं त्रैलोक्यं न त्वया त्याज्य मे समेस्तु वरः परः। स्तोत्रेण यस्तथैतेन त्वां स्तोष्यत्यब्धिसम्भवे स त्वया न परित्याजो द्वितीयोऽस्तु वरो मम। श्रीरुवाच त्रैलोक्यं त्रिदशश्रेष्ठा न सन्त्यक्ष्यामि वाशव दत्तो वरो मयायं ते स्तोत्राराधनतुष्टया। यश्च सायं तथा प्रातः स्तोत्रेणानेन मानवः स्तोष्यते चेन्न तस्याहं भविष्यामि पराङ्मुखे। श्रीपराशर उवाच एवं वरं ददौ देवी देवराजाय वै पुरा मैत्रेय श्रीमहाभागा स्तोत्राराधनतोषिता। भृगोः ख्यात्यां समुत्पन्नाः श्रीः पूर्वमुदधेह पुनः देवदानवयत्नेन प्रसूतामृतमन्थने। एवं यदा जगत्स्वामी देवराजो जनार्दनः अवतारः करोत्येषा तदा श्रीस्तत्सहायनी। पुनश्च पद्मा सम्भूता यदा दित्यो भवद्धरिः यदा च भार्गवो रामस्तदा भूद्धरणे त्वेयं राघवत्वे भवत्सीता रुक्मणी कृष्णजन्मनि। अन्येषु चावतारेषु विष्णोरेखानपायनी देवत्वे देवदेहेयं मानुषत्वे च मानुषे। विष्णोर्देहानुरूपां वै करोत्येषात्मनस्तनुं यश्चैतच्छृणुयाज्जन्म लक्ष्म्या यश्च पठेन्नरः। श्रियो नाव्यच्युतिस्तस्य गृहे यावत्कुलत्रयं पठ्यते येषु चैवर्षे गृहेषु श्रीस्तवं मुने। अलक्ष्मीः कलहाधारा न ते स्वास्ते कदाचन एतत्ते कथितं ब्रह्मन् यन्मां त्वं परिपृच्छसि। क्षीराब्धौ श्रीर्यथा जाता पूर्वं भृगुसुता सती इति सकलविभूत्यवाप्तिहेतुः स्तुतिर्यमिन्द्रमुखोद्गता हि लक्ष्म्याः अनुदिनमिह पठ्यते नृभिर्यैर्वसति न तेषु कदाचिदप्यलक्ष्मीः वसति न तेषु कदाचिदप्यलक्ष्मीः। श्री विष्णुपुराणे महालक्ष्मी स्तोत्रम संपूर्णम्। श्री सूक्तम् ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवी जुषतां कांसोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिनाशः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे चोत्पिपाशामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टाङ्करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवये श्रियं
मनसः काममाकूतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजा भूता मयि शम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिकले तव समे गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावह आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो मावह तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योश्वान् विन्देयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुह्यादाज्यमन्वहम् श्रियः पञ्चदशर्चञ्च श्रीकामः सततं जपेत् श्रियः पञ्चदशर्चञ्च श्रीकामः सततं जपेत्। श्रीकनकधारास्तोत्रम् वन्दे वन्दारुमन्दार मिन्दिरानन्दकन्दलम् अमन्दानन्दसन्दोह बन्धुरं सिन्धुराननम् अङ्गं हरेः पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधति वदने मुरारेः प्रेमत्रपा प्रणिहितानि गतागतानि मालादृशोर्मधुकरेव महोत्पलेया श्यामे श्रियं दिशतु सागरसम्भवायाः विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निषीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्ष्मनेत्रं भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाः बाह्वन्तरे मधुजितः श्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमा वहतु मे कमलालयायाः कालाम्बुदालिललितो रसिकैटभारे धाराधरे स्फुरति या तडिदङ्गनेव मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापतेत्तदिह मन्थरमीक्षणार्धं मन्दालसं च मकरालयकन्यकायाः दद्याद्दयानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशौ विसण्डे दुष्कर्मघर्ममपनीयचिराय दूरं नारायणप्रणयनीनयनाम्बुवाहः इष्टाविशिष्टमतयोऽपि यया दयार्द्र दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते
दृष्टिः प्रहृष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करविष्टरायाः गीर्देवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिसुसंस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैः त्वां मुरारीहृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलतमांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यम् दिग्हस्तिभिः कनककुम्भमुखावसृष्ट स्वर्वाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेष लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय माम किञ्चनानां प्रथमं पात्रमकृत्रिमं दयाया स्तुवन्ति ये स्तुतिभिरमीभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाः भवन्ति ते भुवि बुधभाविताशयाः। श्रीमच्छङ्कराचार्यकृतं श्रीकनकधारास्तोत्रं सम्पूर्णम्। श्रीमहालक्ष्मीस्तोत्रम्। श्रीगणेशाय नमः। श्रीपराशर उवाच सिंहासनगतः शक्रः सम्प्राप्य त्रिदिवं पुनः देवराज्ये स्थितो देवीं तुष्टावाब्जकरां ततः इन्द्र उवाच नमस्ये सर्वलोकानां जननीमब्जसम्भवां श्रियमुन्निद्रपद्माक्षीं विष्णुवक्षस्थलस्थितां पद्मालयां पद्मकरां पद्मपत्रनिभेक्षणां वन्दे पद्ममुखीं देवीं पद्मनाभप्रियामहं त्वं सिद्धिस्त्वं स्वधा स्वाहा सुधा त्वं लोकपावनी संध्या रात्रिः प्रभाभूतिर्मेधा श्रद्धा सरस्वती राजविद्या महाविद्या गुह्यविद्या च शोभने आत्मविद्या च देवी त्वं विमुक्तिफलदायिनी आन्वेक्षके त्रयी वार्ता दण्डनीतिस्त्वमेव च सौम्या सौम्यैर्जगद्रूपैस्त्वयैतद्देवि पूरितं का त्वन्या त्वामृते देवी सर्वयज्ञमयं वपुः अध्यास्ते देवदेवस्य योगचिन्त्यं गदाभृतः
त्वया देवि परित्यक्तं सकलं भुवनत्रयं विनष्टप्रायमभवत् त्वयेदानीं समेधितं दाराः पुत्रास्तथा गारा सुहृद्धान्यधनादिकं भवत्येतन्महाभागे नित्यं त्वद्वीक्षणान्नृणां शरीरारोग्यमैश्वर्यमरिपक्षक्षयः सुखं देवि त्वद्दृष्टिदृष्टानां पुरुषाणां न दुर्लभं त्वमम्बा सर्वभूतानां देवदेवो हरिः पिता त्वयैतद्विष्णुना चाम्ब जगद्व्याप्तं चराचरं मानः कोशस्तथा गोष्ठं मा गृहं मा परिच्छदं मा शरीरं कलत्रं च त्यजेथाः सर्वपावनी मा पुत्रान् मा सुहद्वर्गान् मा पशून् मा विभूषणं त्यजेथा मम देवस्य विष्णोर्वक्षः स्थलाश्रये सत्त्वेन सत्यशौचाभ्यां तथा शीलादिभिर्गुणैः त्यजन्ते ते नराः सद्यः सन्त्यक्ता ये त्वयामले त्वयावलोकिताः सद्यः शीलाद्यैरखिलैर्गुणैः कुलैश्वर्यैश्च पूज्यन्ते पुरुषा निर्गुणा अपि सश्लाघ्यः सगुणी धन्यः सकुलीनः सबुद्धिमान् शशूरः स च विक्रान्तो यस्त्वया देवि वीक्षितः सद्यो वैगुण्यमायान्ते शीलाद्याः सकला गुणाः पराङ्गमुखे जगद्धात्रे यस्य त्वं विष्णुवल्लभे न ते वर्णयितुं शक्ता गुणान् जिह्वापि वेधसः प्रसीद देवि पद्माक्षी मास्त्याक्षीः कदाचन श्रीपराशर उवाच एवं श्रीः संस्तुता सम्यक् प्राह हृष्टा शतक्रतुं शृण्वतां सर्वदेवानां सर्वभूतस्थिता द्विज श्रीरुवाच परितुष्टास्मि देवेश स्तोत्रेणानेन ते हरे वरं वृणीष्व यत्तिष्ठो वरदाहं तवागता इन्द्र उवाच वरदा यदि मे देवी वरार्हो यदि वाप्यहं त्रैलोक्यं न त्वया त्याज्य मे समेस्तु वरः परः स्तोत्रेण यस्तथैतेन त्वां स्तोष्यत्यब्धिसम्भवे स त्वया न परित्याजो द्वितीयोऽस्तु वरो मम श्रीरुवाच त्रैलोक्यं त्रिदशश्रेष्ठा न सन्त्यक्ष्यामि वाशव दत्तो वरो मयायं ते स्तोत्राराधनतुष्टया यश्च सायं तथा प्रातः स्तोत्रेणानेन मानवः स्तोष्यते चेन्न तस्याहं भविष्यामि पराङ्मुखे श्रीपराशर उवाच एवं वरं ददौ देवी देवराजाय वै पुरा मैत्रेय श्रीमहाभागा स्तोत्राराधनतोषिता भृगोः ख्यात्यां समुत्पन्नाः श्रीः पूर्वमुदधेह पुनः देवदानवयत्नेन प्रसूतामृतमन्थने एवं यदा जगत्स्वामी देवराजो जनार्दनः अवतारः करोत्येषा तदा श्रीस्तत्सहायनी पुनश्च पद्मा सम्भूता यदादित्यो भवद्धरिः यदा च भार्गवो रामस्तदा भूद्धरणे त्वेयं राघवत्वे भवत्सीता रुक्मणी कृष्णजन्मनि अन्येषु चावतारेषु विष्णोरेखानपायनी देवत्वे देवदेहेयं मानुषत्वे च मानुषे विष्णोर्देहानुरूपां वै करोत्येषात्मनस्तनुं यश्चैतशृणुयाज्जन्म लक्ष्म्या यश्च पठेन्नरः श्रियो नाव्यच्युतिस्तस्य गृहे यावत् कुलत्रयं पठ्यते येषु चैवर्षे गृहेषु श्रीस्तवं मुने अलक्ष्मीः कलहाधारा न ते स्वास्ते कदाचन एतत्ते कथितं ब्रह्मन् यन्मां त्वं परिपृच्छसि क्षीराब्धौ श्रीर्यथा जाता पूर्वं भृगुसुता सती इति सकलविभूत्यवाप्तिहेतुः स्तुतिर्यमिन्द्रमुखोद्गता हि लक्ष्म्या अनुदिनमिह पठ्यते नृभिर्यैर्वसति न तेषु कदाचिदप्यलक्ष्मीः वसति न तेषु कदाचिदप्यलक्ष्मीः।
श्रीविष्णुपुराणे महालक्ष्मीस्तोत्रं सम्पूर्णम्। श्रीसूक्तम्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवे श्रीर्मा देवी जुषताम् कांसोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवे श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिनाशः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे चोत्पिपाशामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टाङ्करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवे श्रियं मनसः काममाकुतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु सन्निग्धानि चिकले तव समे गृहे निचदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योश्वान् विन्देयं पुरुषानहम् यः शुचिः प्रयतो भूत्वा जुह्यादाज्यमन्वहम् श्रियः पञ्चदशर्चञ्च श्रीकामः सततं जपेत् श्रियः पञ्चदशर्चञ्च श्रीकामः सततं जपेत्। श्रीकनकधाराय स्तोत्रम्। वन्दे वन्दारुमन्दार मिन्दिरानन्दकन्दलम् अमन्दानन्दसन्दोह बन्धुरं सिन्धुराननम् अङ्गं हरेः पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधति वदने मुरारेः प्रेमत्रपाप्रणिहितानि गतागतानि मालादृशोर्मधुकरेव महोत्पलेया शामे श्रियं दिशतु सागरसम्भवायाः विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निषीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्ष्मनेत्रम् भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाः बाह्वन्तरे मधुजितः श्रितकौस्तुभेया
हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः कालाम्बुदालिललितो रसिकैटभारे धाराधरे स्फुरति या तडिदङ्गनेव मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापतेत्तदिह मन्थरमीक्षणार्धं मन्दालसं च मकरालयकन्यकायाः दद्याद्दयानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशौ विसण्डे दुष्कर्मघर्ममपनीय चिराय दूरं नारायणप्रणयनीनयनाम्बुवाहः इष्टाविशिष्टमतयोऽपि यया दयार्द्र दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिः प्रहृष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करविष्टरायाः गीर्देवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैः त्वां मुरारीहृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलतमांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यम् दिग्हस्तिभिः कनककुम्भमुखावसृष्ट स्वर्वाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेष लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय मां किञ्चनानां प्रथमं पात्रमकृत्रिमं दयाया स्तुवन्ति ये स्तुतिभिरमेभिरन्वहम् त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाः
भवन्ति ते भुवि बुधभाविताशयाः। श्रीमच्छङ्कराचार्यकृतं श्रीकनकधारास्तोत्रं सम्पूर्णम्। श्रीमहालक्ष्मीस्तोत्रम्। श्रीगणेशाय नमः। श्रीपराशर उवाच सिंहासनगतः शक्रः सम्प्राप्य त्रिदिवं पुनः देवराज्ये स्थितो देवीं तुष्टावाब्जकरां ततः। इन्द्र उवाच नमस्ये सर्वलोकानां जननीमब्जसम्भवां श्रियमुन्निद्रपद्माक्षीं विष्णुवक्षस्थलस्थितां पद्मालयां पद्मकरां पद्मपत्रनिभेक्षणां वन्दे पद्ममुखीं देवीं पद्मनाभप्रियामहं। त्वं सिद्धिस्त्वं स्वधा स्वाहा सुधा त्वं लोकपावनी संध्या रात्रिः प्रभाभूतिर्मेधा श्रद्धा सरस्वती राजविद्या महाविद्या गुह्यविद्या च शोभने आत्मविद्या च देवी त्वं विमुक्तिफलदायिनी आन्वेक्षके त्रयी वार्ता दण्डनीतिस्त्वमेव च सौम्या सौम्यैर्जगद्रूपैस्त्वयैतद्देवि पूरितं का त्वन्या त्वामृते देवी सर्वयज्ञमयं वपुः अध्यास्ते देवदेवस्य योगचिन्त्यं गदाभृतः त्वया देवी परित्यक्तं सकलं भुवनत्रयं विनष्टप्रायमभवत् त्वयेदानीं समेधितं दाराः पुत्रास्तथा गारा सृहद्धान्यधनादिकं भवत्येतन्महाभागे नित्यं त्वद्वीक्षणान्नृणां शरीरारोग्यमैश्वर्यमरिपक्षक्षयः सुखं देवि त्वद्दृष्टिदृष्टानां पुरुषाणां न दुर्लभं त्वमम्बा सर्वभूतानां देवदेवो हरिः पिता त्वयैतद्विष्णुना चाम्ब जगद्व्याप्तं चराचरं मानः कोशस्तथा गोष्ठं मा गृहं मा परिच्छदं मा शरीरं कलत्रं च त्यजेथाः सर्वपावनी मा पुत्रान् मा सुहद्वर्गान् मा पशून् मा विभूषणं त्यजेथा मम देवस्य विष्णोर्वक्षः स्थलाश्रये सत्त्वेन सत्यशौचाभ्यां तथा शीलादिभिर्गुणैः त्यजन्ते ते नराः सद्यः सन्त्यक्ता ये त्वयामले त्वयावलोकिताः सद्यः शीलाद्यैरखिलैर्गुणैः कुलैश्वर्यैश्च पूज्यन्ते पुरुषा निर्गुणा अपि सश्लाघ्यः सगुणी धन्यः सकुलीनः सबुद्धिमान् शशूरः स च विक्रान्तो यस्त्वया देवि वीक्षितः सद्यो वैगुण्यमायान्ते शीलाद्याः सकला गुणाः पराङ्गमुखे जगद्धात्रे यस्य त्वं विष्णुवल्लभे न ते वर्णयितुं शक्ता गुणान् जिह्वापि वेधसः प्रसीद देवि पद्माक्षी मास्त्याक्षीः कदाचन। श्रीपराशर उवाच एवं श्रीः संस्तुता सम्यक् प्राह हृष्टा शतक्रतुं शृण्वतां सर्वदेवानां सर्वभूतस्थिता द्विज। श्रीरुवाच परितुष्टास्मि देवेश स्तोत्रेणानेन ते हरे वरं वृणीष्व यत्तिष्ठो वरदाहं तवागता। इन्द्र उवाच वरदा यदि मे देवी वरार्हो यदि वाप्यहं त्रैलोक्यं न त्वया त्याज्य मे समेस्तु वरः परः स्तोत्रेण यस्तथैतेन त्वां स्तोष्यत्यब्धिसम्भवे स त्वया न परित्याजो द्वितीयोऽस्तु वरो मम। श्रीरुवाच त्रैलोक्यं त्रिदशश्रेष्ठा न सन्त्यक्ष्यामि वाशव दत्तो वरो मयायं ते स्तोत्राराधनतुष्टया यश्च सायं तथा प्रातः स्तोत्रेणानेन मानवः स्तोष्यते चेन्न तस्याहं भविष्यामि पराङ्मुखे। श्रीपराशर उवाच एवं वरं ददौ देवी देवराजाय वै पुरा मैत्रेय श्रीमहाभागा स्तोत्राराधनतोषिता
भृगोः ख्यात्यां समुत्पन्नाः श्रीः पूर्वमुदधेह पुनः देवदानवयत्नेन प्रसूतामृतमन्थने। एवं यदा जगत्स्वामी देवराजो जनार्दनः अवतारः करोत्येषा तदा श्रीस्तत्सहायनी। पुनश्च पद्मा सम्भूता यदा दित्यो भवद्धरिः यदा च भार्गवो रामस्तदा भूद्धरणे त्वेयं राघवत्वे भवत्सीता रुक्मणी कृष्णजन्मनि। अन्येषु चावतारेषु विष्णोरेखानपायनी। देवत्वे देवदेहेयं मानुषत्वे च मानुषे विष्णोर्देहानुरूपां वै करोत्येषात्मनस्तनुं। यश्चैतशृणुयाज्जन्म लक्ष्म्या यश्च पठेन्नरः श्रियो नाव्यच्युतिस्तस्य गृहे यावत्कुलत्रयं। पठ्यते येषु चैवर्षे गृहेषु श्रीस्तवं मुने। अलक्ष्मीः कलहाधारा न ते स्वास्ते कदाचन एतत्ते कथितं ब्रह्मन् यन्मां त्वं परिपृच्छसि। क्षीराब्धौ श्रीर्यथा जाता पूर्वं भृगुसुता सती इति सकलविभूत्यवाप्तिहेतुः। स्तुतिर्यमिन्द्रमुखोद्गता हि लक्ष्म्याः अनुदिनमिह पठ्यते नृभिर्यैर्वसति न तेषु कदाचिदप्यलक्ष्मीः। वसति न तेषु कदाचिदप्यलक्ष्मीः। श्री विष्णुपुराणे महालक्ष्मी स्तोत्रं सम्पूर्णम्। श्रीसूक्तम्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। तां म आवह जातवेदो लक्ष्मीमनपगामिनीं। यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम्। अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं। श्रियं देवीमुपहवे श्रीर्मा देवी जुषतां। कांसोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं। पद्मे स्थितां पद्मवर्णां तामिहोपहवे श्रियं। चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां। तां पद्मिनीमीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः। तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः। उपैतु मां देवसखः कीर्तिश्च मणिना सह। प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे। चोत्पिपाशामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम्। अभूतिमसमृद्धिं च सर्वां निर्नुद मे गृहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टाङ्करीषिणीम्। ईश्वरीं सर्वभूतानां तामिहोपहवे श्रियम्। मनसः काममाकुतिं वाचः सत्यमसीमहि। पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः। कर्दमेन प्रजा भूता मयि सम्भव कर्दम। श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु स्निग्धानि चिकले तव समे गृहे। निच देवीं मातरं श्रियं वासय मे कुले। आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं। चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं। सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। तां म आवह जातवेदो लक्ष्मीमनपगामिनीं। यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान्विन्देयं पुरुषानहम्। यः शुचिः प्रयतो भूत्वा जुह्यादाज्यमन्वहम्। श्रियः पञ्चदशर्चञ्च श्रीकामः सततं जपेत्। श्रियः पञ्चदशर्चञ्च श्रीकामः सततं जपेत्। श्रीकनकधारास्तोत्रम्। वन्दे वन्दारुमन्दार मिन्दिरानन्दकन्दलं।
अमन्दानन्दसन्दोह बन्धुरं सिन्धुराननम् अङ्गं हरेः पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधति वदने मुरारेः प्रेमत्रपाप्रणिहितानि गतागतानि मालादृशोर्मधुकरेव महोत्पलेया श्यामे श्रियं दिशतु सागरसम्भवायाः विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निषीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्ष्मनेत्रम् भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाः वाह्वन्तरे मधुजितः श्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमा वहतु मे कमलालयायाः कालाम्बुदालिललितो रसिकैटभारे धाराधरे स्फुरति या तडिदङ्गनेव मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापतेत्तदिह मन्थरमीक्षणार्धम् मन्दालसं चमकरालयकन्यकायाः दद्याद्दयानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशौ विसण्डे दुष्कर्मघर्ममपनीय चिराय दूरं नारायणप्रणयनीनयनाम्बुवाहः इष्टाविशिष्टमतयोऽपि यया दयार्द्र दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिः प्रहृष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करविष्टरायाः गीर्देवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षी
त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये। यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैः त्वां मुरारिहृदयेश्वरीं भजे। सरसिजनिलये सरोजहस्ते धवलतमांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यम्। दिग्हस्तिभिः कनककुम्भमुखावसृष्ट स्वर्वाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेष लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं। कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय मां किञ्चनानां प्रथमं पात्रमकृत्रिमं दयाया। स्तुवन्ति ये स्तुतिभिरमीभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां। गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाः। भवन्ति ते भुवि बुधभाविताशयाः। श्रीमच्छङ्कराचार्यकृतं श्रीकनकधारास्तोत्रं सम्पूर्णम्। श्रीमहालक्ष्मीस्तोत्रं। श्रीगणेशाय नमः। श्रीपराशर उवाच सिंहासनगतः शक्रः सम्प्राप्य त्रिदिवं पुनः देवराज्ये स्थितो देवीं तुष्टावाब्जकरां ततः। इन्द्र उवाच नमस्ये सर्वलोकानां जननीमब्जसम्भवां श्रियमुन्निद्रपद्माक्षीं विष्णुवक्षस्थलस्थितां पद्मालयां पद्मकरां पद्मपत्रनिभेक्षणां वन्दे पद्ममुखीं देवीं पद्मनाभप्रियामहं। त्वं सिद्धिस्त्वं स्वधा स्वाहा सुधा त्वं लोकपावनी संध्या रात्रिः प्रभाभूतिर्मेधा श्रद्धा सरस्वती राजविद्या महाविद्या गुह्यविद्या च शोभने आत्मविद्या च देवी त्वं विमुक्तिफलदायिनी आन्वेक्षके त्रयी वार्ता दण्डनीतिस्त्वमेव च सौम्या सौम्यैर्जगद्रूपैस्त्वयैतद्देवि पूरितम् का त्वन्या त्वामृते देवी सर्वयज्ञमयं वपुः अध्यास्ते देवदेवस्य योगचिन्त्यं गदाभृतः त्वया देवि परित्यक्तं सकलं भुवनत्रयं विनष्टप्रायमभवत् त्वयेदानीं समेधितम् दाराः पुत्रास्तथा गारा सृहद्धान्यधनादिकम् भवत्येतन्महाभागे नित्यं त्वद्वीक्षणान्नृणाम् शरीरारोग्यमैश्वर्यमरिपक्षक्षयः सुखम् देवि त्वद्दृष्टिदृष्टानां पुरुषाणां न दुर्लभम् त्वमम्बा सर्वभूतानां देवदेवो हरिः पिता त्वयैतद्विष्णुना चाम्ब जगद्व्याप्तं चराचरम् मानः कोशस्तथा गोष्ठं मा गृहं मा परिच्छदम् मा शरीरं कलत्रं च त्यजेथाः सर्वपावनी मा पुत्रान् मा सुहद्वर्गान् मा पशून् मा विभूषणम् त्यजेथा मम देवस्य विष्णोर्वक्षः स्थलाश्रये सत्त्वेन सत्यशौचाभ्यां तथा शीलादिभिर्गुणैः त्यजन्ते ते नराः सद्यः सन्त्यक्ता ये त्वयामले त्वयावलोकिताः सद्यः शीलाद्यैरखिलैर्गुणैः कुलैश्वर्यैश्च पूज्यन्ते पुरुषा निर्गुणा अपि सश्लाघ्यः सगुणी धन्यः सकुलीनः सबुद्धिमान् शशूरः स च विक्रान्तो यस्त्वया देवि वीक्षितः
सद्यो वैगुण्यमायान्ते शीलाद्याः सकला गुणाः पराङ्गमुखे जगद्धात्रे यस्य त्वं विष्णुवल्लभे न ते वर्णयितुं शक्ता गुणान् जिह्वापि वेधसः प्रसीद देवि पद्माक्षी मास्त्याक्षी कदाचन। श्रीपराशर उवाच एवं श्रीः संस्तुता सम्यक् प्राह हृष्टा शतक्रतुं शृण्वतां सर्वदेवानां सर्वभूतस्थिता द्विज। श्रीरुवाच परितुष्टास्मि देवेश स्तोत्रेणानेन ते हरे वरं वृणीष्व यत्तिष्ठो वरदाहं तवागता। इन्द्र उवाच वरदा यदि मे देवी वरार्हो यदि वाप्यहं त्रैलोक्यं न त्वया त्याज्य मे समेस्तु वरः परः। स्तोत्रेण यस्तथैतेन त्वां स्तोष्यत्यब्धिसम्भवे स त्वया न परित्याजो द्वितीयोऽस्तु वरो मम। श्रीरुवाच त्रैलोक्यं त्रिदशश्रेष्ठा न सन्त्यक्ष्यामि वाशव दत्तो वरो मयायं ते स्तोत्राराधनतुष्टया। यश्च सायं तथा प्रातः स्तोत्रेणानेन मानवः स्तोष्यते चेन्न तस्याहं भविष्यामि पराङ्मुखे। श्रीपराशर उवाच एवं वरं ददौ देवी देवराजाय वै पुरा मैत्रेय श्रीमहाभागा स्तोत्राराधनतोषिता। भृगोः ख्यात्यां समुत्पन्नाः श्रीः पूर्वमुदधेह पुनः देवदानवयत्नेन प्रसूतामृतमन्थने। एवं यदा जगत्स्वामी देवराजो जनार्दनः अवतारः करोत्येषा तदा श्रीस्तत्सहायनी। पुनश्च पद्मा सम्भूता यदा दित्यो भवद्धरिः यदा च भार्गवो रामस्तदा भूद्धरणे त्वेयं राघवत्वे भवत्सीता रुक्मणी कृष्णजन्मनि। अन्येषु चावतारेषु विष्णोरेखानपायनी देवत्वे देवदेहेयं मानुषत्वे च मानुषे विष्णोर्देहानुरूपां वै करोत्येषात्मनस्तनुं। यश्चैतच्छृणुयाज्जन्म लक्ष्म्या यश्च पठेन्नरः श्रियो नाव्यच्युतिस्तस्य गृहे यावत्कुलत्रयं पठ्यते येषु चैवर्षे गृहेषु श्रीस्तवं मुने। अलक्ष्मीः कलहाधारा न ते स्वास्ते कदाचन एतत्ते कथितं ब्रह्मण्यन्मां त्वं परिपृच्छसि। क्षीराब्धौ श्रीर्यथा जाता पूर्वं भृगुसुता सती इति सकलविभूत्यवाप्तिहेतुः स्तुतिर्यमिन्द्रमुखोद्गता हि लक्ष्म्याः अनुदिनमिह पठ्यते नृभिर्यैर्वसति न तेषु कदाचिदप्यलक्ष्मीः वसति न तेषु कदाचिदप्यलक्ष्मीः। श्री विष्णुपुराणे महालक्ष्मी स्तोत्रम संपूर्णम्। श्री सूक्तम् ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवी जुषतां कांसोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिनाशः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे चोत्पिपाशामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम्
अभूतिमसमृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टाङ्करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवये श्रियं मनसः काममाकुतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिकले तव समे गृहे निचदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावह आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो मावह तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योश्वान् विन्देयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुह्यादाज्यमन्वहम् श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत् श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत्। श्रीकनकधारास्तोत्रम् वन्दे वन्दारुमन्दार मिन्दिरानन्दकन्दलम् अमन्दानन्दसन्दोह बन्धुरं सिन्धुराननम् अङ्गं हरेः पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधति वदने मुरारेः प्रेमत्रपा प्रणिहितानि गतागतानि मालादृशोर्मधुकरेव महोत्पलेया श्यामे श्रियं दिशतु सागरसम्भवायाः विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निषीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्ष्मनेत्रं भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाः बाह्वन्तरे मधुजितः श्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमा वहतु मे कमलालयायाः कालाम्बुदालिललितो रसिकैटभारे धाराधरे स्फुरति या तडिदङ्गनेव मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापतेत्तदिह मन्थरमीक्षणार्धं मन्दालसं च मकरालयकन्यकायाः दद्याद्दयानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशौ विसण्डे दुष्कर्मघर्ममपनीयचिराय दूरं नारायणप्रणयनीनयनाम्बुवाहः
इष्टाविशिष्टमतयोऽपि यया दयार्द्र दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिः प्रहृष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करविष्टरायाः गीर्देवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैः त्वां मुरारीहृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलतमांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यम् दिग्हस्तिभिः कनककुम्भमुखावसृष्ट स्वर्वाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेष लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय मां किञ्चनानां प्रथमं पात्रमकृत्रिमं दयायाः स्तुवन्ति ये स्तुतिभिरमीभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाः भवन्ति ते भुवि बुधभाविताशयाः। श्रीमच्छङ्कराचार्यकृतं श्रीकनकधारास्तोत्रं सम्पूर्णम्।